श्री कवच पुराण दिवाकर विरचित मराठी ओम ॐ गणेशाय नमः ॐ द्रां दत्तात्रेयाय नमः श्रीगणेशासिवन्धुनि श्रीव्यासाति नमनकरुनि श्रीदत्तचरणिमाथेवुनि श्रीदत्तकवच देतसे श्रीदत्तात्रेयकवच अङ्गिरसऋषिं चेवच स्तोत्रमहामन्त्रसा च छन्द ओ विरूपः परमात्मा श्रीदत्तात्रेय देवतायासि धेय ऐं क्लीं बीजशक्तिमय स्वाहकारकीलक यास्तोत्रमन्त्रा सा जप करिताभावे पूर्णनिष्पाप दत्तप्रसादमाप लाभावाः संकल्प ध्यान श्रीदत्तात्रेयान्से ध्यान तेथे लागले माझे मन संयमी ऋषी जाचे चरण सेवितातिनिरन्तर उज्ज्वलकान्तिकमलापरि गुप्तपणे संचरे पृथ्वीवरी माहिष्मती नगरी जरी नदी तिरी विहार करित से हायती वर, कृपा करुनी भक्तावर संकटे निवारी योगारूढ जो प्रसन्न वदन त्या करितो वंदन त्या दत्ता श्रद्धेने प्रार्थुन दत्त कवच म्हणतसे कवच योगीश पूर्व दिशेसी माधवतो माधवतोऽग्नेयेसि सर्वात्मा रक्षो दक्षिणेसि भक्तवत्सलनैरुत्य ब्रह्मण्यतो पश्चिमेसि दिगम्बरतो वायव्येसि सुव्रतरक्षो उत्तरेसि भद्रदतो ईशान्य विष्णुरक्षोऽधरदिशेसि सर्वगरक्षो सर्वदिशासि दत्तात्रेयरक्षो शीर्षासि मौनिशेखरललाट सर्वज्ञरक्षो भ्रूमध्यासि दयानिधि मम नेत्रासि महायोगी नासिकेसि श्रुतिप्रियतो श्रवणेन्द्रिये मनोजवरक्षो स्कन्धासि पुरुषोत्तमपार्श्वभागासि जो वरदाता कार्तवीर्यासि तो रक्षोकरदोनि अघसंहारि रक्षि नखांसि भयापह कुक्षिंसि नारायणात्मकवक्षांसि स्तनांसि हि मम रक्षो सर्वलोकान्सा नियामक मम होव होवो रक्षक अच्युत होव उदरक्षक महात्मकरक्षो नाभिते अत्रिपुत्ररक्षो कटीसि शाश्वतरक्षो पोट्र्यांसि नग्नवेषधरगुहांसि परात्परकरो रक्षण त्रिकालज्ञरक्षवङ्कासि शङ्करतो मम जाणूसि मायाजीततो रक्षण रक्षणकरो सर्वदा स्वये प्रभूतो गोफ्यासि सदा भोगीतो चरणासि सदा योगिकराङ्गुलीसि सर्वशरीर रक्षोहे। त्रिकालज्ञरक्षो देहासि सर्वगरक्षो रोमारोमासि ऐषे रक्षो सर्वथ मजसि दत्तात्रेयभगवान् भगवान् दत्तासि नमन सर्वलोकजाकरितिवन्दन सर्वान् जो करी नियमन सर्वतन्त्रे ज्यापासूनि सर्वकामना सफलकरित सर्वविद्यापारङ्गत सर्वयोगीन्द्रशरणयेत मुनीन्द्र हि जयाला सर्व भक्तांचे करिरक्षण व्रत करी धारण ज्याचे संचरण विलक्षण भासतसे उन्मत्त जाहला अथवा वाच जन्मला किंबधिर किं भोळा लोकाचार मानी नग्नपणे करी संचार ऐसा जो गुरु खरोखर वंदन त्याची चरणावर नमन हे फिरफिरूनि भगवान् दत्तात्रेयासि त्यामुनी पतिसी अभयदाता देवासि रक्षसांसा नाशक निवारणकरि उपद्रवांशे दुष्टमन्त्रतन्त्रयन्त्रांशे उच्चाटनकरि दुष्टग्रहांसे सर्वरोगनष्टकरि ॐ ह्रीं क्रों क्षौं क्रूं हौं हूं श्रीं मन्त्रबीजरूपसूक्ष्मणुनिमी वन्दितो ॐ नमो भगवंता कार्तवीर्याचा उद्धारकर्ता रेवानदीजिखेळता धन्यदर्शन पावति माहिष्मतीनगरात् निवासजो सदा करीत अनसूयेचा असे सूत अत्रिनयना सुखदेयि जोक्षणमात्रे करुण तिन्हिलोकि संपन्न दत्तात्रेय तो रक्षक निवारी ब्रह्म राक्षसाते भूतप्रेतवेतालाते पिशाच्चशाकिनी डाकिनी ते पूतनादिग्रहादिका आश्रितांसे हरण दत्तात्रेय तो भगवान न साष्टांगी माझे करितास्मरण एकदा हि करिता स्मरण सन्निद्ध योगिश चरण तयाचे मी वन्दितो सर्वकार्ये मम साधोत करी करीहीत हुंफट् स्वाहा उच्चारित कवच सम्पूर्णकरीतसे फलश्रुतिः हे कवचस्वीकारा वे श्रद्धे ने नरे ऐकावे लिहुनि धारण करावे संपुटात अंगावरी, नित्ययांसे करिता पठन सर्वकार्ये साधती पूर्ण सर्वत्र विजय पावुन यशथोरमेळवी सङ्कटयेता राजद्वारि भयङ्कर वासङ्गरि अराजकदेशभरि तरीति न च बाधति नौका बुडताप्रवाहात् प्राणभयमोठे उपस्थित चोरसर्वस्वलुटित अग्निभयवा उपजे अयसि एता सङ्कटे कवचरक्षणकरी नेटे व्याघ्रसिंहादिकऊठे जीवावरीष्वापद लांडगे विशारी विशारीयुरग अरण्यात् वालागे आग सापडे न कोठे मार्ग नीबिडवनी चुकोनी तरि निर्भयराहि गिरिकुहरि ब्रह्मराक्षसहि कायकरि गन्धर्वभूतयक्षसत्वरि उडवुनी देयि कवचहे दुष्टग्रहवाडाकिनि शाकिनि पिशाच्चे त्रास देता कवच पठणी त्रासदेता कवचपठनी पीडत्याचि टलेल निपुत्रिकासि पुत्रलाभ निर्धनासि धनलाभ विद्यार्थ्यासि विद्यालाभ मोक्षलाभे साधका रोगी सुटे रोगिसुटे रोगापासूनि अपस्मारक्षयव्याधितूनि बन्दिसुटे कवच प्रभावे सुखमिणे एक दोन तीन दिवस, चार चारदिवस वा विशेष पक्ष अथवा पूर्णमास ज्वर असायेतसे मस्तकी उठतसे शूल शीतबाधा उष्णज्वाल वायुविकार हि सबळ दूरहोय कवचाने कवचपठणे सत्वरि सरस्वती कृपा करी, विवादी विवादिप्रतिपक्षावरी विजयतो लाभेल सर्वग्रह अनुकूल सम्पत्ति मिले विपुल सकलकामना सफल दत्तप्रसादे होतील, ऐसे श्री दत्तकवच अङ्गिरसमुनिं चे सत्यवच ब्रह्म वैवर्तपुराणसाच मन्त्रयुक्त संस्कृत तयाची बहुजनासाठि ओ विरचलयली मराठी दिवाकरकवि चित्ति सुलभपणे वीनयाने दत्तचरणि नम्रहोनि प्रतिदिनि मणता इष्टफलमिळूनि धन्यहोय गुरुभक्त श्रीदत्तकवच सम्पूर्ण श्रीगुरुदत्त त्रेयार्पणमस्तु